कृत्रिमैश्चापि सर्वतः समलंकृतां ये केचित् पादपास्तत्र पुष्पोपगफलोपगाः सच्छत्र सवितर्दीकाः सर्वे सौवर्णवेदिकाः लताप्रतानैर्बहुभिः पर्णैश्च बहुभिर्वृतां काञ्चनीं शिंशपात्मिकां ददर्श स महाकपिः वृतां हेममयीभिस्तु वेदिकाभिसमन्ततः सोपश्यद्भूमिभागांश्च नगप्रस्रवणानि च सुवर्णवृक्षान् परान् ददर्श शिचिसन्निभान् तेषां द्रुमाणां प्रभया मेरोरिव महाकपिः अमन्यत तदा वीरः काञ्चनोऽस्मीति सर्वतः तान् काञ्चनान् वृक्षगणान् मारुतेन प्रकम्पितान् किङ्किणीशतनिर्घोषान् दृष्ट्वा विस्मयमागमत् सुपुष्पिताग्रान् रुचिरां तरुणाङ्कुरपल्लवान् तामारुह्य महावेगः शिंशपां पर्णसंभृताम् इतो द्रक्ष्यामि वैदेही रामदर्शनलालसाम् इतश्चेतश्च दुःखार्तां सम्पतन्तीं यदृच्छया अशोकवनिका चेयं दृढं रम्या दुरात्मनः चन्दनैश्चम्पकैश्चापि बकुलैश्च विभूषिता इयं च नलिनी रम्या द्विजसङ्गनिषेविता इमां सा राजमहिषी नूनमेष्यति जानकी सा रामा राजमहिषी राघवस्य प्रिया सती वनसञ्चारकुशला ध्रुवमेष्यति जानकी अथवा मृगशावाक्षी वनस्यास्य विचक्षणा वनमेष्यति साद्येह रामचिन्ता सुकर्षिता रामशोकाभिसन्तप्ता सा देवी वामलोचना वनवासरता नित्यं येष्यते वनचारिणी वने चराणां सततं नूनं स्पृहयते पुरा रामस्य दयिताचार्या जनकस्य सुता सती सन्ध्याकालमनाश्यामा ध्रुवमेष्यति जानकी नदीं च मां शुभजलां सन्ध्यार्ते वरवर्णिनी तस्याश्चाप्यनुरूपेयम् अशोकवनिका शुभा शुभाया पार्थिवेन्द्रस्य पत्नी रामस्य सम्मता यदि जीवति सा देवी ताराधिपणिभानना आगमिष्यति सावश्यम् इमां शीतजलां नदीम् एवं तु मत्वा हनुमान् महात्मा प्रतीक्षमानो मनुजेन्द्रपत्नीम् अवेक्षमानश्च ददर्श सर्वं सुपुष्पिते पर्णघने निलीनः इत्यार्षे
श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये सुंदरकांडे चतुर्दश सर्गः।